अथ षष्ठोऽध्यायः श्रीभगवानुवाच अनाशित कर्मफलम् कार्यम् कर्म करोति यः स संन्यासी च योगी च न निरग्नि न चाक्रिय यम् संन्यासमिति प्राहुर् योगम् तम् विन्दि पाण्डव न यः संन्यस्तसङ्कल्पो योगी भवति कंशन आरुरुक्षो मुनिर्योगम् कर्म कारणमुच्यते योगारूढस्य तस्यैव समकारणमुच्यते यदा हीनेन्द्रियार्थेषु न कर्म स्वनुसज्जते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते उद्धरे दात्मनात्मानम् नात्मानमवसादयेत् आत्मेव यात्मनो बन्धु रात्मेव रिपुरात्मन बन्धुरात्मात्मनस्तस्य येनात्मैवात्मनाजित अनात्मनस्तु शत्रुत्वे वर्तेतात्मेव सत्त्ववत् हितात्मन प्रशान्तस्य परमात्मा समाहित शीतोष्णसुखदुःखेषु तथा मानापमानयो ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रिय युक्त इत्युच्यते योगी समलोष्टा समकांशन सूरिन्मित्रादासीन मध्यस्थस्य बन्धुषु साधुष्वपि च पापेषु सम्बुद्धिर्विशिष्यते योगी युञ्जित सतत मात्मानं रहसीसद एकाकीयत चित्तात्मा निराशीर परिग्रह शुचोदेशे प्रतिष्ठाप्य स्थिरमासनमात्मन नात्युचितं नातिनीचं चैराजिन् कुशोत्तरम् तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रिय उपविश्यासनयुञ्जात् दुग्गमात्मविनुष्यते समकार्यशिरोग्रीवं धारयन्नचलं स्थिर सम्प्रेक्ष्य नासिकग्रं स्वं कृतश्चानवलोकयन् प्रशान्तात्मा विगतभृब्रह्मचारी वर्ते सदा मनसंयममर्चितो युक्त आसितमत्वर युञ्जनेवं सदात्मानं योगी नियतमानस शान्तिं निर्वाणपरमां मदसंस्थामधिगच्छति नात्यस्तनस्तु योगोऽस्ति न चेकान्तमुनस्नद न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनीयतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृह सर्वकामेभ्यो युक्त इत्युच्यते तदा तदा दीपो निवातस्थो नैङ्गते स्वपुमा स्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मन यत्रोपरमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुखमात्यन्तिति गम्यत्तद् बुद्धिर्गायमतीन्द्रियं वेति यत्र चैवायं यस्ते चरति तद्वत् यं लभद्वाचा परं लाभं मन्यते नाधिकं तत् यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्यादिदुःखसंयोग वियोगं योगसङ्गीतम् स निश्चयेन योक्तव्यो योगो निर्वण्ण चेतसा सङ्कल्पपरवान् कामास् त्यक्त्वा सर्वानशेषत मनसेवेन्द्रियग्रामं विनियम्य समन्तत शनैशनैरुपरमेतद् बुद्धया धृतिगहितया आत्मसंस्थम मन कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतो निःसृति मनश्चञ्चलमस्थिरं ततस्ततो नियम्येतदात् मन्येव वशं नयेत् प्रशान्तमनसंयेनं योगिनं सुखमुत्तमम् उपेति सान्तरेशं ब्रह्मभूतमकल्मदं युञ्जनैवं सदात्मानं योगी विगतकल्मद सुखेन भ्रंस संस्पस मत्यन्तसुखमस्नुदे सर्वभूतस्ममात्मानं सर्वभूतादिचात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शन यो मां पश्यन्ति सर्वत्र सर्वं च मयि पश्यति तस्यानं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजत्येकत्वमासीत् सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मपम्येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मत अर्जुन उवाच योऽयं योगस्तव्याप्रोक्त साम्येन मधुसूदन एतस्यां न पश्यामि चञ्चलत्वात्तिष्ठितं स्थिरां चञ्चलमिमनः कृष्ण प्रमाथि वरवद्धनं तस्यां निग्रहं मन्ये वायुरेव सुदुष्करं श्रीभगवान् उवाच असंशयं महाभाव मनो दुर्निग्रहं चरम् अभ्यासेन तु कौन्तेय वैराग्येण च गह्यते असंयत्तात्मना योगो दुष्प्रापयति मे मति वस्यात्मना तु यतता शक्यो वाप्तुमुपायत अर्जुन उवाच अयते श्रद्धयोपेता योगाच्चलित्तं मानस अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति कच्चिन्नोभविभ्रष्टश्चिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमुडो ब्रह्मणपति एतन्मे संशयं कृष्णं क्षेतु महर्षिशेषत त्वदन्यसंशयस्यास चेता न युपपद्यते श्रीभगवान् उवाच पार्थनेवेनामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोकान् नुश्रिता शाश्वती समा शुचीनां श्रीमतां गेहे योगभ्रष्टोऽभिजायते अथवा योगिनामेव
कुले भवति धीमताम् एतद्भि दुर्लभतरम् लोके जन्म यदिदृशम् तत्रम् तम् बुद्धि संयोगम् लभते पौर्वदेहिकम् यतते च ततो भूय संसिदो कुरुनन्दन पूर्वाभ्यासेन तेनेव नियते यव सोभित जिज्ञासुरपि योग्यस शब्द ब्रह्मादि वर्धते प्रयत्नाद्यतमानस्तु योग्य संशुद्ध क्रीभस अनेक जन्म संसिद्धस ततो याति परमां गतिं तपस्वीभ्योऽधिको योगी ज्ञानीभ्यो भीमतोऽधिक कर्मिभ्यश्चाधिको योगी तस्माद् योगी भवार्जुन योगिनामपि सर्वेषां मद्गतिं तातरात्मना श्रद्धावान् भजते यो मां स मे युक्ततमोमत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे आत्मसंयमयोगो नाम षष्ठो अध्यायः।